धूपं समाहं धूपं धूपादि आत्मजं समर्पयामि। काय? समर्पयामि, प्रार्थनापूर्वक नमस्करोमि। चापी दे बडी चापी ही। दीप दीप ॐ प्रभातं मङ्गलगौराणं संस्थापमासनं सर्वदेवं जगदृष्टं दीपयं प्रतिपूज्यता। ॐ गणपतये दीपं नमः, वरुणाय दीपं नमः, आदित्यादि नवग्रहस्य दीपं नमः, इन्द्रादि दस्योपाय दीपं नमः, ग्रामदेवताय दीपं नमः, दीपं नमः, दीपं नमः, दीपदीपमण्डलति आत्मनिर्णयं समर्पयामि। तदपि आत्मनिर्णयं समर्पयामि, प्रार्थनापूर्वकं नमस्करोमि। ॐ वीक्षणं दक्षिणश्चैवं ताडनं चापवङ्कनं देवमुद्रामृतियुक्तं जप सर्वत्र संस्कृति। ॐ शर्करा स्वाहा। ॐ गणपतये आवाहनं स्वाहा, आत्मरूपराय आवाहनं स्वाहा, इन्द्रादि दशयोगाय आवाहनं स्वाहा, ॐ रामदेवताय आवाहनं स्वाहा, आत्मनं समर्पयामि। ॐ राय आत्मनं समर्पयामि, प्रार्थनापूर्वकं नमस्करोमि। ॐ नायं देहि रसो देहि श्रियं देहि त्वमेव च पुत्रपौत्रपौत्रं च देहि मे गणरायकं। वरुणतो प्रसन्नसि जलानामधिकारकं पूजयेयच्चतादुदे सर्वकामार्थसिद्धये। सूर्य सोमकारकं मृगवाङ्गराहवं हेतुरेतुत्रयश्च तु ममायं सर्वदा। इन्द्राग्निगमदैवतं वरुणनिलधनाधिपं शङ्करं पद्मध्वनिस्थम् अनन्तपातुमं सदा। स्थाने सूर्यं नमस्तुभ्यं सर्वसौभाग्यदायिनी स्थानं कामपदा मातो सदा मङ्गलकारिणी। ॐ गणपत्यादि पञ्चदेवता गणपत्यादि द्वाविंशदेवताभ्यो अभयपद्मपादि ध्याने ध्यानपुष्पाञ्जलि समर्पयामि, प्रार्थनापूर्वकं नमस्करोमि। नमस्कारः। कलस्य सौख्य रुद्रं कण्ठे विष्णुं प्रगतितम् अधेशैव ब्रह्मा धीमातृणास्तुता उच्युतं सागरा सप्त सप्ततिपासवेदिनि उदरे सर्वतीर्थानि चिन्तन्तं चिन्तन्तं हर भव। ॐ श्री विष्णु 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 ध्याये भारतरत्नायते गुरुसोमप्रदामि शरणहरि शङ्खचक्रवाणी द्वारकान्वयच्युतं गोविन्दं पुनरिगच्छक्षमा स्मरागम। ॐ विस्मर विष्णु विष्णु अद्य पुण्यः विशिष्टाय भोप्रदेशे अद्य पौषमासि प्रतिपदया तीर्थो अर्घवास भृगुवासरी मृगजनामधेयं क्षेत्रे श्री भास्कर एवं विधिविशेषणविशिष्टाय पौर्णतीर्थो सान्दर्यस्य गोत्रस्य अस्मिन् यजमानस्य अक्षयकुमारवीरवर्मणः। देवलक्ष्मी पद्मालया दिव्ये एषो बन्धो नमः। देवलक्ष्मी पद्मालया दिव्ये एषो सिद्धो एवं स्वाहा। देवलक्ष्मी पद्मालया दिव्ये एषो पुष्पं षट्। देवलक्ष्मी पद्मालया दिव्ये एषो धूपार्थे पुष्प दीपार्थे पुष्प धूपदीपमाल्यते माल्यपुष्पं स्वाहा। ओम गजलक्ष्मी देवी पद्माय नमः। ओम गजलक्ष्मी पद्माय सुमत्राय च। गजलक्ष्मी पद्माय सुपुष्पे नमः। गजलक्ष्मी पद्माय सुपादाय नमः। गजलक्ष्मी पद्माय सुपाद्य नमः। गजलक्ष्मी पद्माय सुअर्घ्यं स्वाहा। गजलक्ष्मी पद्माय सुअर्घ्यार्थम् आचमनं स्वाहा। ओम गजलक्ष्मी पद्माय सुगन्धो नमः। गजलक्ष्मी पद्माय सुगन्धो नमः। गजलक्ष्मी पद्माय सिन्धुरेवं स्वाहा। सिन्धुरेवं स्वाहा। गजलक्ष्मी पद्माय पुष्पं बहुषट्। गजलक्ष्मी पद्माय धूपार्थे पुष्प दीपार्थे पुष्प धूपदीपमाल्यते माल्यपुष्पं स्वाहा। ओम वैभवलक्ष्मी कमलादिव्ये नमः। ओम वैभवलक्ष्मी कमलादिव्ये उत्तराय च। वैभवलक्ष्मी कमलादिव्ये पुष्पे नमः आसन नमः। वैभवलक्ष्मी कमलादिव्ये पुष्पे नमः पादासन नमः। वैभवलक्ष्मी कमलादिव्ये एषोपाद्यं नमः। वैभवलक्ष्मी कमलादिव्ये अर्घ्योदक स्वाहा। वैभवलक्ष्मी कमलादिव्ये एषो आचमनीयं स्वाहा। वैभवलक्ष्मी कमलादिव्ये नन्दो नमः। वैभवलक्ष्मी कमलादिव्ये सिन्धुरेवं स्वाहा। वैभवलक्ष्मी कमलादिव्ये पुष्पं बहुषट्। वैभवलक्ष्मी कमलादिव्ये धूपार्थे पुष्प दीपार्थे पुष्प धूपदीपमाल्यर्थी माल्यपुष्पं स्वाहा। ओम मर्त्यलक्ष्मी श्रीदेव्ये नमः। मर्त्यलक्ष्मी श्रीदेव्ये अत्राय च। मर्त्यलक्ष्मी श्रीदेव्ये सुमुनां पुष्पे नमः आसन नमः। मर्त्यलक्ष्मी श्रीदेव्ये पुष्पे नमः पादासन नमः। मर्त्यलक्ष्मी श्रीदेव्ये एषो पाद्यं नमः। मर्त्यलक्ष्मी श्रीदेव्ये एषो अर्घ्यदोक स्वाहा। मर्त्यलक्ष्मी श्रीदेव्ये अर्घ्यार्थम् आचमनीयं स्वाहा। मर्त्यलक्ष्मी श्रीदेव्ये एषो गन्धो नमः। मर्त्यलक्ष्मी श्रीदेव्ये सिन्धुरेवं स्वाहा। मर्त्यलक्ष्मी श्रीदेव्ये एषो पुष्पं बहुषट्। मर्त्यलक्ष्मी श्रीदेव्ये धूपार्थे पुष्प दीपार्थे पुष्प धूपदीपमाल्यते माल्यपुष्पं स्वाहा। ओम ऐश्वर्यलक्ष्मी हरिप्रियाय नमः। अत्राय गच्छ। ऐश्वर्यलक्ष्मी हरिप्रियाय पुष्पे नमः आसन नमः। ऐश्वर्यलक्ष्मी हरिप्रियाय पुष्पे नमः पादासन नमः। ऐश्वर्यलक्ष्मी हरिप्रियाय पाद्यं नमः। ऐश्वर्यलक्ष्मी हरिप्रियाय अर्घ्यदोक स्वाहा। ऐश्वर्यलक्ष्मी हरिप्रियाय एषो आत्मनार्थं नमः। ऐश्वर्यलक्ष्मी हरिप्रियाय एषो गन्धो नमः। ऐश्वर्यलक्ष्मी हरिप्रियाय एषो सिन्धुरेवं स्वाहा। ऐश्वर्यलक्ष्मी हरिप्रियाय पुष्पं बहुषट्। ऐश्वर्यलक्ष्मी हरिप्रियाय धूपार्थे पुष्प दीपार्थे पुष्प धूपदीपमाल्यते माल्यपुष्पं स्वाहा। ओम राजलक्ष्मी इंदिरा देवी नमः। इंदिरा देवी अत्र आगच्छ। राजलक्ष्मी इंदिरा देवी पुष्पे नमः आसन नमः। राजलक्ष्मी इंदिरा देवी पुष्पे नमः पादासन नमः। राजलक्ष्मी पुनः इंदिरा देवी एषो पाद्यं नमः। राजलक्ष्मी इंदिरा देवी अर्घ्यदोक स्वाहा। राजलक्ष्मी इंदिरा देवी आचमनं समर्पयामि। राजलक्ष्मी इंदिरा देवी सुगन्धो नमः। राजलक्ष्मी इंदिरा देवी एषो सिन्धुरेवं स्वाहा। राजलक्ष्मी इंदिरा देवी एषो धूपार्थे पुष्पं बहुषट्। राजलक्ष्मी इंदिरा देवी एषो धूपार्थे पुष्प दीपार्थे पुष्प धूपदीपमाल्यते माल्यपुष्पं स्वाहा। ओम गृहलक्ष्मी लोकमाता लोकमाताभ्यै नमः। गृहलक्ष्मी लोकमाताभ्यै अत्र आगच्छ। गृहलक्ष्मी लोकमाताभ्यै पुष्पे नमः आसन नमः। गृहलक्ष्मी लोकमाताभ्यै पुष्पे नमः पादासन नमः। गृहलक्ष्मी लोकमातायै एषो पाद्यं नमः। गृहलक्ष्मी लोकमातायै स्वर्गलोक स्वाहा। गृहलक्ष्मी लोकमातायै अज्ञाते आचमनीयं स्वाहा। गृहलक्ष्मी लोकमाताये एषो बन्धो नमः। गृहलक्ष्मी लोकमाताये एषं सिन्धुरेवं स्वाहा। गृहलक्ष्मी लोकमाताये एषं पुष्पं षट्। गृहलक्ष्मी लोकमाताये धूपाद्य पुष्प दीपाद्य पुष्प धूपदीपमाल्यर्थे माल्यपुष्पं स्वाहा षट्। गृहलक्ष्मी लोकमाताये धूपदीपमाल्यर्थे माल्यपुष्पं स्वाहा षट्। ओम संतानलक्ष्मी क्षीराब्धि तनया देवी नमः। संतानलक्ष्मी क्षीराब्धि तनया त्रागच्छ। संतानलक्ष्मी क्षीराब्धि तनया पुष्पेण आसन नमः। संतानलक्ष्मी क्षीराब्धि तनया पुष्पेण पादासन नमः। क्षीराब्धि तनया पुष्पेण पुष्पेणानं पाद्यं नमः। ओम क्षीराब्धि तनया एषं पाद्य अर्घ्यं स्वाहा। क्षीराब्धि तनया दिव्ये एषं अर्घ्यार्थं आसम्यं स्वाहा। क्षीराब्धि तनया दिव्ये एषो गन्धो नमः। क्षीराब्धि तनया दिव्ये एषं सिन्धुरेवं स्वाहा। संतानलक्ष्मी क्षीराब्धि तनया दिव्ये एषं धूपार्थ पुष्प दीपार्थ पुष्प धूपदीपमाल्यर्थे माल्य पुष्पं स्वाहा। पाताललक्ष्मी उमा दिव्ये नमः। रमा ओम पाताललक्ष्मी रमा दिव्ये एषो अत्र आगच्छ। पाताललक्ष्मी रमा दिव्ये पुष्पे नमः नमः। पाताललक्ष्मी रमा दिव्ये एषो पादासन नमः। पाताललक्ष्मी रमा दिव्ये एषो पाद्यं नमः। पाताललक्ष्मी रमा दिव्ये एषो अर्घ्यलोक स्वाहा। पाताललक्ष्मी रमा दिव्ये अर्घ्यार्थं आचमनीयं स्वाहा। आचमनं स्वाहा। रमा पाताललक्ष्मी रमा दिव्ये एषो गन्धो नमः। पाताललक्ष्मी रमा दिव्ये सिन्धुरेवं स्वाहा। पाताललक्ष्मी रमा दिव्ये एषो पुष्पं षट्। पाताललक्ष्मी रमा दिव्ये धूपाद्य पुष्प दीपाद्य पुष्प धूपदीपमाल्यर्थे माल्यपुष्पं स्वाहा। बहुशो।